नमस्ते, मम नाम नारायणः। भवत्याः नाम किम्? मम नाम बिन्दु। भवतः नाम किम्? मम नाम नारायणः। अहं नारायणः। का भवती? अहं बिन्दु। कः भवान्? अहं नारायणः। कस्याः नाम तनुजा? मम नाम एव तनुजा। कस्याः नाम बिन्दु? मम नाम एव बिन्दु। किं भवत्याः नाम सरोजा वा? नैव, मम नाम सरोजा नास्ति, मम नाम बिन्दु। किं भवत्याः नाम सरोजा वा? नैव, मम नाम सरोजा नास्ति, मम नाम तनुजा। काहं? भवती बिन्दु, का अहम्? भवती तनुजा। कः सः? सः नारायणः। का सा? सा तनुजा।